नमो नमः सर्वेभ्य सर्वाभ्यश्च सुभाषितं मनः हरति हृदयं आकर्षयति स्नेहमपि बद्धं करोति मैत्रीं कारयति विपदं दूरं करोति सद्ज्ञानं आवर्षयति सर्वमेव सुभाषितेन संभवति। यत् कार्यं सुभाषितेन भवति तत् कार्यं अन्येन न भवति। एकाक्षरम् ओम इत्यनेन अस्माकं कल्याणं भवति। वयं ज्येष्ठान् प्रणमामः। अनुजेषु स्नेहः वर्तते, शिष्टाचारेणैव समायाति। सन्तोषैव पुरुषस्य परं निधानम्, शिष्टाचारेण सन्तोषः प्राप्यते। सन्तोषार्थं जनाः शिष्टाः भवन्ति, स्त्रियः शिष्टाः भवन्ति, पुरुषाः शिष्टाः भवन्ति। सन्तोषः सर्वेषां धनं वर्तते। सन्तोषार्थं सर्वे कार्यं कुर्वन्ति। सर्पाः पवनं पिबन्ति किन्तु दुर्बलाः न सन्ति। सर्पाः विषक्ताः, दंशनेन जनान् मारयन्ति, पशून् मारयन्ति। शुष्कैः तृणैः वनगजा बलिनो भवन्ति। वने हस्तिनः शुष्कं तृणं खादित्वा बलिनः भवन्ति। यत् प्राप्यते तत् भक्षयित्वा बलिनः भवन्ति। बले न्यूनता न दृश्यते, परंतु बले सक्रियता दृश्यते। ते महाबलिनः सन्ति। भद्वीः ज्ञातमस्ति कथं वस्त्रकारः वस्त्रं सिव्यति। एकस्मिन् दिने किञ्चिदपि नासीत्। हस्ति यदा याचते किमपि खादितुं, तदा एकेन एकया शुचिकया पीडां यच्छति। हस्ति क्रोधेन गच्छति, स्नानं कृत्वा कर्दमादिकम् आनीय तस्य उपरि क्षिपति, सर्वं वस्त्रं कलुषितं करोति। एवमपि भवति। अर्थात् यदा वयम् अशिष्टं व्यवहारं कुर्मः, तदा अशिष्टताङ्गपि प्राप्नुमः। अस्माभिः एतत् न करणीयम्। शुष्कैः तृणैः वनगजाः बलिनो भवन्ति। वनगजाः शुष्कं तृणं खादित्वा दुर्बलाः न सन्ति, बलवन्तः सन्ति। ते वस्त्रकारान् अपि पीडयन्ति, सर्वान् पीडयन्ति, गृहमपि त्रोडयन्ति, वृक्षं त्रोडयन्ति, किमपि कुर्वन्ति। वन्यैः फलैर्मुनिवराः क्षपयन्ति कालः। ये मुनिवराः सन्ति ते वन्यफलं खादित्वा समयं यापयन्ति। मुनिवराः जंगले जातं फलं गृहीत्वा, मूलं गृहीत्वा सन्तोषेन समयं यापयन्ति। सत्यं सन्तोष एव पुरुषस्य परं निधानम्। आत्मसन्तोषः पुरुषस्य परं निधानम् अस्ति, श्रेष्ठनिधानम् अस्ति। सन्तोषार्थम् अस्माभिः कार्यं करणीयम्। सर्पाः पिबन्ति पवनं, न च दुर्बलास्ते, शुष्कैस्त्रिणैर्वनगजा बलिनो भवन्ति। वन्यैः फलैर्मुनिवराः क्षपयन्ति कालं, सन्तोष एव पुरुषस्य परं निधानम्। मुनिवराः सन्ति, ते जङ्गलस्य फलं मिलं मूलं खादित्वा कालं क्षपयन्ति, कालं यापयन्ति। तेषां कृते दुःखं नास्ति, मुनीनां कृते दुःखं नास्ति, छात्राणां कृते दुःखं नास्ति, सामान्यजनानां कृते दुःखं नास्ति,
महिलानां कृते दुःखं नास्ति, बालानां कृते दुःखं नास्ति, केषाञ्चित् केषाञ्चन कृते दुःखं नास्ति। दुःखं एव शरीरात् जायते, सुखमपि शरीरे जायते। वयं सुखार्थम् एव कर्म कृत्वा आत्मसंतोषेण स्थातव्यम् इति कथनस्य भावः। अत्र सर्पाणां विषये कथितं, गजानां विषये कथितं, मुनिवराणां विषये कथितं, सर्वोपरि एवं परमसत्यमस्ति यत् संतोषेव पुरुषस्य परम निधानम्। संतोष एव पुरुषस्य परम निधानम्। आत्मसंतोषः सर्वेषां उपरि वर्तते, आत्मसंतोषार्थं कार्यं करणीयमिति। नमो नमः।